अर्जुनकृत श्रीदुर्गास्तोत्रम्। अर्जुन उवाच। नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कुमारी काली कापाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते चण्डिचण्डे नमस्तुभ्यं तारिणी वरवर्णिनी कात्यायनी महाभागे कराली विजये जये शिखिपिञ्छध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गके खेटकधारिणी गोपेन्द्रस्यानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषासुरप्रिये नित्यं कौशिकी पीतवासिनी अट्टहासे कोकमुखे नमस्ते स्तुरणप्रिये उमेशाखम्भरे श्वेते कृष्णे कैटभनाशिनी हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी। स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते। कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान्। त्वं जम्भनी मोहिनी च माया ह्रीः श्रीस्तथैव च सन्ध्या प्रभावती चैव सावित्री जननी तथा तुष्टिः पुष्टिर्धृतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः। स्तुतासि त्वं महादेवी विशुद्धेरान्तरात्मना जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजिरे। इति श्रीमन्महाभारते भीष्मपर्वाणि त्रयोविंशोऽध्यायो अर्जुनकृतश्रीदुर्गास्तोत्रं सम्पूर्णं। श्रीमात्रे नमः। अर्जुनकृतश्रीदुर्गास्तोत्रम्। अर्जुन उवाच। नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कुमारी काली कापाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते चण्डिचण्डे नमस्तुभ्यं तारिणी वरवर्णिनी कात्यायनी महाभागे कराली विजये जये शिखिपिञ्छध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गखेटकधारिणी गोपेन्द्रस्यानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषासुरप्रिये नित्यं कौशिकी पीतवासिनी अट्टहासे कोकमुखे नमस्ते स्तुरणप्रिये उमेशाखम्भरी श्वेते कृष्णे कैटभनाशिनी हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी। स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते। कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान्। त्वं जम्भनी मोहिनी च माया ह्रीः श्रीस्तथैव च सन्ध्या प्रभावती चैव कला सावित्री जननी तथा तुष्टिः पुष्टिर्धृतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः। स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजिरे। इति श्रीमन्महाभारते भीष्मपर्वाणि त्रयोविंशोऽध्यायो अर्जुनकृतश्रीदुर्गास्तोत्रं सम्पूर्णं। श्रीमात्रे नमः। अर्जुनकृत श्रीदुर्गास्तोत्रम्। अर्जुन उवाच। नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कुमारी काली कापाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते चण्डिचण्डे नमस्तुभ्यं तारिणी वरवर्णिनी कात्यायनी महाभागे कराली विजये जये शिखिपिञ्छध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गखेटकधारिणी गोपेन्द्रस्यानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषासुरप्रिये नित्यं कौशिकी पीतवासिनी अट्टहासे कोकमुखे नमस्ते स्तुरणप्रिये उमेशाखम्भरी श्वेते कृष्णे कैटभनाशिनी हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी। स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते। कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान्। त्वं जम्भनी मोहिनी च माया ह्रीः श्रीस्तथैव च सन्ध्या प्रभावती चैव सावित्री जननी तथा तुष्टिः पुष्टिर्धृतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः। स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजिरे। इति श्रीमन्महाभारते भीष्मपर्वाणि त्रयोविंशोऽध्यायो अर्जुनकृतश्रीदुर्गास्तोत्रं सम्पूर्णं। श्रीमात्रे नमः। अर्जुनकृत श्रीदुर्गास्तोत्रम्। अर्जुन उवाच। नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कुमारी कालिका पाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते। चण्डि चण्डे नमस्तुभ्यं तारिणी वरवर्णिनी कात्यायनी महाभागे कराली विजये जये। शिखिपिञ्छध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गखेटकधारिणी गोपेन्द्रशानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषासुरप्रिये नित्यं कौशिकी पीतवासिनी अट्टहासे कोकमुखे नमस्ते स्तुरणप्रिये उमे शाकम्भरी श्वेते कृष्णे कैटभनाशिनी हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते। कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान् त्वं जम्भनी मोहिनी च माया ह्रीः श्रीस्तथैव च सन्ध्या प्रभावती चैव सावित्री जननी तथा तुष्टिः पुष्टिर्धृतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजिरे। इति श्रीमन्महाभारते भीष्मपर्वाणि त्रयोविंशोऽध्यायो अर्जुनकृतश्रीदुर्गास्तोत्रं सम्पूर्णं। श्रीमात्रे नमः। अर्जुनकृत श्रीदुर्गास्तोत्रम्। अर्जुन उवाच। नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कुमारी कालिका पाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते। चण्डि चण्डे नमस्तुभ्यं तारिणी वरवर्णिनी कात्यायनी महाभागे कराली विजये जये। शिखिपिञ्छध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गखेटकधारिणी गोपेन्द्रशानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषासुरप्रिये नित्यं कौशिकी पीतवासिनी अट्टहासे कोकमुखे नमस्ते स्तुरणप्रिये उमे शाकम्भरी श्वेते कृष्णे कैटभनाशिनी हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते। कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान् त्वं जम्भनी मोहिनी च माया ह्रीः श्रीस्तथैव च सन्ध्या प्रभावती चैव सावित्री जननी तथा तुष्टिः पुष्टिर्धृतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजिरे। इति श्रीमन्महाभारते भीष्मपर्वाणि त्रयोविंशोऽध्यायो अर्जुनकृतश्रीदुर्गास्तोत्रं सम्पूर्णं। श्रीमात्रे नमः। अर्जुनकृत श्रीदुर्गास्तोत्रम्। अर्जुन उवाच। नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कुमारी कालिका पाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते। चण्डि चण्डे नमस्तुभ्यं तारिणी वरवर्णिनी कात्यायनी महाभागे कराली विजये जये। शिखिपिञ्छध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गखेटकधारिणी गोपेन्द्रशानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषासुरप्रिये नित्यं कौशिकी पीतवासिनी अट्टहासे कोकमुखे नमस्ते स्तुरणप्रिये उमे शाकम्भरी श्वेते कृष्णे कैटभनाशिनी हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते। कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान् त्वं जम्भनी मोहिनी च माया ह्रीः श्रीस्तथैव च सन्ध्या प्रभावती चैव सावित्री जननी तथा तुष्टिः पुष्टिर्धृतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजिरे। इति श्रीमन्महाभारते भीष्मपर्वाणि त्रयोविंशोऽध्यायो अर्जुनकृतश्रीदुर्गास्तोत्रं सम्पूर्णं। श्रीमात्रे नमः। अर्जुनकृत श्रीदुर्गास्तोत्रम्। अर्जुन उवाच। नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी। कुमारी काली कापाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमोस्तुते। चण्डि चण्डे नमस्तुभ्यं तारिणी वरवर्णिनि कात्यायनी महाभागे कराले विजये जये। शिखिपिञ्छध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गखेटकधारिणि गोपेन्द्रशानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषाशुप्रिये नित्यं कौशिकी पीतवासिनि अट्टहासे कोकमुखे नमस्ते सुरणप्रिये। उमेशाखम्भरी श्वेते कृष्णे कैठवनाशिनि हिरण्याक्षी विरूपाक्षी धूम्राक्षी नमोऽस्तु ते। वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते। कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान्। त्वं जम्भनी मोहिनी च माया ह्रीश्रीस्तथैव च सन्ध्या प्रभावती चैव सावित्री जननी तथा तुष्टिः पुष्टिर्धृतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः। स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजिरे। इति श्रीमन्महाभारते भीष्मपर्वाणि त्रयोविंशोऽध्याये अर्जुनकृतश्रीदुर्गास्तोत्रं सम्पूर्णं। श्रीमात्रे नमः। अर्जुनकृत श्रीदुर्गास्तोत्रम्। अर्जुन उवाच। नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कुमारी काली कापाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते। चण्डि चण्डे नमस्तुभ्यं तारिणी वरवर्णिनी कात्यायनी महाभागे कराली विजये जये। शिखिपिञ्छध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गखेटकधारिणि गोपेन्द्रस्यानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषाशुप्रिये नित्यं कौशिकी पीतवासिनी अट्टहासे कोकमुखे नमस्ते स्तुरणप्रिये। उमेशाखम्भरे श्वेते कृष्णे कैठवनाशिनी हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तदा वेदान्त उच्यते। कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान्। त्वं जम्भनी मोहिनी च माया हरिः च सन्ध्या प्रभावती चैव सावित्री जननी तथा तुष्टिः पुष्टिर्धृतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः। स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजिरे। इति श्रीमन्महाभारते भीष्मपर्वाणि त्रयोविंशोऽध्यायो अर्जुनकृत श्रीदुर्गास्तोत्रं सम्पूर्णं। श्रीमात्रे नमः। अर्जुनकृत श्रीदुर्गास्तोत्रम्। अर्जुन उवाच। नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कुमारी काली कापाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते। चण्डि चण्डे नमस्तुभ्यं तारिणी वरवर्णिनि कात्यायनी महाभागे कराले विजये जये। शिखिपिञ्छध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गखेटकधारिणि गोपेन्द्रस्यानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषाशुप्रिये नित्यं कौशिकी पीतवासिनी अट्टहासे कोकमुखे नमस्ते स्तुरणप्रिये। उमेशाखम्भरी श्वेते कृष्णे कैठवनाशिनी हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते। कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान्। त्वं जम्भनी मोहिनी च माया हरिः च सन्ध्या प्रभावती चैव सावित्री जननी तथा तुष्टिः पुष्टिर्धृतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः। स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजिरे। इति श्रीमन्महाभारते भीष्मपर्वाणि त्रयोविंशोऽध्यायो अर्जुनकृत श्रीदुर्गास्तोत्रं सम्पूर्णं। श्रीमात्रे नमः। अर्जुनकृत श्रीदुर्गास्तोत्रम्। अर्जुन उवाच। नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी। कुमारी कालिका पाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते। चण्डि चण्डे नमस्तुभ्यं तारिणी वरवर्णिनी कात्यायनी महाभागे कराली विजये जये। सिकिपिञ्छध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गखेटकधारिणि गोपेन्द्रशानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषासुप्रिये नित्यं कौशिकी पीतवासिनी। अट्टहासे कोकमुखे नमस्ते स्तुरणप्रिये उमे शाकम्भरी श्वेते कृष्णे कैठवनाशिनी हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते। कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान् त्वं जम्भनी मोहिनी च माया ह्रीः श्रीस्तथैव च सन्ध्या प्रभावती चैव सावित्री जननी तथा तुष्टिः पुष्टिर्धृतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजिरे। इति श्रीमन्महाभारते भीष्मपर्वाणि त्रयोविंशोऽध्यायो अर्जुनकृत श्रीदुर्गास्तोत्रं सम्पूर्णं। श्रीमात्रे नमः। अर्जुनकृत श्रीदुर्गास्तोत्रम्। अर्जुन उवाच। नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कुमारी कालिका पाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते। चण्डि चण्डे नमस्तुभ्यं तारिणी वरवर्णिनी कात्यायनी महाभागे कराली विजये जये। सिकिपिञ्छध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गखेटकधारिणी गोपेन्द्रशानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषासुप्रिये नित्यं कौशिकी पीतवासिनी। अट्टहासे कोकमुखे नमस्ते स्तुरणप्रिये उमे शाकम्भरी श्वेते कृष्णे कैठवनाशिनी हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते। कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान् त्वं जम्भनी मोहिनी च माया ह्रीः श्रीस्तथैव च सन्ध्या प्रभावती चैव सावित्री जननी तथा तुष्टिः पुष्टिर्द्युतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजिरे। इति श्रीमन्महाभारते भीष्मपर्वाणि त्रयोविंशोऽध्यायो अर्जुनकृत श्रीदुर्गास्तोत्रं सम्पूर्णं। श्रीमात्रे नमः। अर्जुनकृत श्रीदुर्गास्तोत्रम्। अर्जुन उवाच। नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कुमारी कालिका पाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते। चण्डि चण्डे नमस्तुभ्यं तारिणी वरवर्णिनी कात्यायनी महाभागे कराली विजये जये। सिकिपिञ्छध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गखेटकधारिणी गोपेन्द्रस्यानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषासुप्रिये नित्यं कौशिकी पीतवासिनी। अट्टहासे कोकमुखे नमस्ते स्तुरणप्रिये उमे शाकम्भरी श्वेते कृष्णे कैठवनाशिनी हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते। कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान् त्वं जम्भनी मोहिनी च माया ह्रीः श्रीस्तथैव च सन्ध्या प्रभावती चैव सावित्री जननी तथा तुष्टिः पुष्टिर्द्युतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजिरे। इति श्रीमन्महाभारते भीष्मपर्वाणि त्रयोविंशोऽध्यायो अर्जुनकृत श्रीदुर्गास्तोत्रं सम्पूर्णं। श्रीमात्रे नमः। अर्जुनकृत श्रीदुर्गास्तोत्रम्। अर्जुन उवाच। नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कुमारी कालिका पाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते। चण्डि चण्डे नमस्तुभ्यं तारिणी वरवर्णिनी। कात्यायनी महाभागे कराळि विजये जये। शिखिपिञ्छध्वजधरे नानाभरणभूषिते। अट्टशूलप्रहरणे खड्गखेटकधारिणी। गोपेन्द्रशानुजे ज्येष्ठे नन्दगोपकुलोद्भवे। महिषासुप्रिये नित्यं कौशिकी पीतवासिनी। अट्टहासे कोकमुखे नमस्ते स्तुरणप्रिये। उमे शाकम्भरी श्वेते कृष्णे कैठवनाशिनी। हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि। जम्बूकटकचैत्येषु नित्यं सन्निहितालये। त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां। स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी। स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती। सावित्री वेदमाता च तदा वेदान्त उच्यते। कान्तारभयदुर्गेषु भक्तानां चालयेषु च। नित्यं वससि पाताले युद्धे जयसि दानवान्। त्वं जम्भनी मोहिनी च माया हरिः श्रीस्तथैव च। सन्ध्या प्रभावती चैव सावित्री जननी तथा। तुष्टिः पुष्टिर्द्युतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी। भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः। स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना। जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजिरे। इति श्रीमन्महाभारते भीष्मपर्वाणि त्रयोविंशोऽध्यायो अर्जुनकृत श्रीदुर्गास्तोत्रं सम्पूर्णं। श्रीमात्रे नमः। अर्जुनकृत श्रीदुर्गास्तोत्रम्। अर्जुन उवाच। नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी। कुमारि काळि कापाळि कपिले कृष्णपिङ्गळे। भद्रकाळी नमस्तुभ्यं महाकाळी नमोऽस्तु ते। चण्डि चण्डे नमस्तुभ्यं तारिणी वरवर्णिनी। कात्यायनी महाभागे कराळि विजये जये। शिखिपिञ्छध्वजधरे नानाभरणभूषिते। अट्टशूलप्रहरणे खड्गखेटकधारिणी। गोपेन्द्रशानुजे ज्येष्ठे नन्दगोपकुलोद्भवे। महिषासुप्रिये नित्यं कौशिकी पीतवासिनी। अट्टहासे कोकमुखे नमस्ते स्तुरणप्रिये। उमे शाकम्भरी श्वेते कृष्णे कैठवनाशिनी। हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि। जम्बूकटकचैत्येषु नित्यं सन्निहितालये। त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां। स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी। स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती। सावित्री वेदमाता च तथा वेदान्त उच्यते। कान्तारभयदुर्गेषु भक्तानां चालयेषु च। नित्यं वससि पाताले युद्धे जयसि दानवान्। त्वं जम्भनी मोहिनी च माया हरिः श्रीस्तथैव च। सन्ध्या प्रभावती चैव सावित्री जननी तथा। तुष्टिः पुष्टिर्द्युतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी। भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः। स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना। जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजिरे। इति श्रीमन्महाभारते भीष्मपर्वाणि त्रयोविंशोऽध्यायो अर्जुनकृत श्रीदुर्गास्तोत्रं सम्पूर्णं। श्रीमात्रे नमः। अर्जुनकृत श्रीदुर्गास्तोत्रम्। अर्जुन उवाच। नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी। कुमारि काळि कापाली कपिले कृष्णपिङ्गळे। भद्रकाळी नमस्तुभ्यं महाकाळी नमोऽस्तु ते। चण्डि चण्डे नमस्तुभ्यं तारिणी वरवर्णिनी। कात्यायनी महाभागे कराळि विजये जये। शिखिपिञ्छध्वजधरे नानाभरणभूषिते। अट्टशूलप्रहरणे खड्गखेटकधारिणी। गोपेन्द्रस्यानुजे ज्येष्ठे नन्दगोपकुलोद्भवे। महिषासुप्रिये नित्यं कौशिकी पीतवासिनी। अट्टहासे कोकमुखे नमस्ते स्तुरणप्रिये। उमे शाकम्भरी श्वेते कृष्णे कैठवनाशिनी। हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि। जम्बूकटकचैत्येषु नित्यं सन्निहितालये। त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां। स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी। स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती। सावित्री वेदमाता च तथा वेदान्त उच्यते। कान्तारभयदुर्गेषु भक्तानां चालयेषु च। नित्यं वससि पाताले युद्धे जयसि दानवान्। त्वं जम्भनी मोहिनी च माया ह्रीः श्रीस्तथैव च। सन्ध्या प्रभावती चैव सावित्री जननी तथा। तुष्टिः पुष्टिर्द्युतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी। भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः। स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना। जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजिरे। इति श्रीमन्महाभारते भीष्मपर्वाणि त्रयोविंशोऽध्यायो अर्जुनकृत श्रीदुर्गास्तोत्रं सम्पूर्णं। श्रीमात्रे नमः। अर्जुनकृत श्रीदुर्गास्तोत्रम्। अर्जुन उवाच। नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी। कुमारि काळि कापाली कपिले कृष्णपिङ्गळे। भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते। चण्डि चण्डे नमस्तुभ्यं तारिणी वरवर्णिनि। कात्यायनी महाभागे कराली विजये जये। शिखिपिञ्छध्वजधरे नानाभरणभूषिते। अट्टशूलप्रहरणे खड्गखेटकधारिणि। गोपेन्द्रशानुजे ज्येष्ठे नन्दगोपकुलोद्भवे। महिषासुरप्रिये नित्यं कौशिकी पीतवासिनि। अट्टहासे कोकमुखे नमस्तेऽस्तु रणप्रिये। उमेशाखम्भरी श्वेते कृष्णे कैठवनाशिनि। हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि। जम्बूकटकचैत्येषु नित्यं सन्निहितालये। त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां। स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी। स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती। सावित्री वेदमाता च तथा वेदान्त उच्यते। कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान्। त्वं जम्भनी मोहिनी च माया ह्रीः श्रीस्तथैव च। सन्ध्या प्रभावती चैव सावित्री जननी तथा। तुष्टिः पुष्टिर्धृतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी। भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः। स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना। जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजिरे। इति श्रीमन्महाभारते भीष्मपर्वाणि त्रयोविंशोऽध्यायो अर्जुनकृतश्रीदुर्गास्तोत्रं सम्पूर्णं। श्रीमात्रे नमः। अर्जुनकृत श्रीदुर्गास्तोत्रम्। अर्जुन उवाच। नमस्ते सिद्धसेनानि आर्ये मन्दरवासिनि। कुमारि काळि कापाली कपिले कृष्णपिङ्गले। भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते। चण्डि चण्डे नमस्तुभ्यं तारिणी वरवर्णिनि। कात्यायनी महाभागे कराली विजये जये। सिकिपिञ्छध्वजधरे नानाभरणभूषिते। अट्टशूलप्रहरणे खड्गखेटकधारिणि। गोपेन्द्रस्यानुजे ज्येष्ठे नन्दगोपकुलोद्भवे। महिषासुरप्रिये नित्यं कौशिकी पीतवासिनि। अट्टहासे कोकमुखे नमस्तेऽस्तु रणप्रिये। उमेशाखम्भरी श्वेते कृष्णे कैटभनाशिनि। हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि। जम्बूकटकचैत्येषु नित्यं सन्निहितालये। त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां। स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी। स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती। सावित्री वेदमाता च तथा वेदान्त उच्यते। कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान्। त्वं जम्भनी मोहिनी च माया ह्रीः श्रीस्तथैव च। सन्ध्या प्रभावती चैव सावित्री जननी तथा। तुष्टिः पुष्टिर्धृतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी। भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः। स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना। जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजिरे। इति श्रीमन्महाभारते भीष्मपर्वाणि त्रयोविंशोऽध्यायो अर्जुनकृतश्रीदुर्गास्तोत्रं सम्पूर्णं। श्रीमात्रे नमः। अर्जुनकृतश्रीदुर्गास्तोत्रम्। अर्जुन उवाच। नमस्ते सिद्धसेनानि आर्ये मन्दरवासिनि। कुमारि काळि कापाली कपिले कृष्णपिङ्गले। भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते। चण्डि चण्डे नमस्तुभ्यं तारिणी वरवर्णिनि। कात्यायनी महाभागे कराली विजये जये। सिकिपिञ्छध्वजधरे नानाभरणभूषिते। अट्टशूलप्रहरणे खड्गखेटकधारिणि। गोपेन्द्रशानुजे ज्येष्ठे नन्दगोपकुलोद्भवे। महिषासुरप्रिये नित्यं कौशिकी पीतवासिनि। अट्टहासे कोकमुखे नमस्तेऽस्तु रणप्रिये। उमेशाखम्भरी श्वेते कृष्णे कैटभनाशिनि। हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि। जम्बूकटकचैत्येषु नित्यं सन्निहितालये। त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां। स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी। स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती। सावित्री वेदमाता च तथा वेदान्त उच्यते। कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान्। त्वं जम्भनी मोहिनी च माया ह्रीः श्रीस्तथैव च। सन्ध्या प्रभावती चैव सावित्री जननी तथा। तुष्टिः पुष्टिर्धृतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी। भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः। स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना। जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजिरे। इति श्रीमन्महाभारते भीष्मपर्वाणि त्रयोविंशोऽध्यायो अर्जुनकृतश्रीदुर्गास्तोत्रं सम्पूर्णं। श्रीमात्रे नमः। अर्जुनकृत श्रीदुर्गास्तोत्रम्। अर्जुन उवाच। नमस्ते सिद्धसेनानि आर्ये मन्दरवासिनि। कुमारि काळि कापाली कपिले कृष्णपिङ्गले। भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते। चण्डि चण्डे नमस्तुभ्यं तारिणी वरवर्णिनि कात्यायनी महाभागे कराळे विजये जये शिखिपिञ्छध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गखेटकधारिणि गोपेन्द्रशानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषासुप्रिये नित्यं कौशिकी पीतवासिनि अट्टहासे कोकमुखे नमस्ते स्तुरणप्रिये उमेशाखम्भरी श्वेते कृष्णे कैठवनाशिनि हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते। कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान् त्वं जम्भनी मोहिनी च माया ह्रीः श्रीस्तथैव च सन्ध्या प्रभावती चैव सावित्री जननी तथा तुष्टिः पुष्टिर्धृतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजरे। इति श्रीमन्महाभारते भीष्मपर्वाणि त्रयोविंशोऽध्यायो अर्जुनकृत श्रीदुर्गास्तोत्रं सम्पूर्णं। श्रीमात्रे नमः। अर्जुनकृत श्रीदुर्गास्तोत्रम्। अर्जुन उवाच। नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कुमारी कालिका पाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते। चण्डि चण्डे नमस्तुभ्यं तारिणी वरवर्णिनि कात्यायनी महाभागे कराली विजये जये शिखिपिञ्छध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गखेटकधारिणि गोपेन्द्रस्यानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषासुप्रिये नित्यं कौशिकी पीतवासिनी अट्टहासे कोकमुखे नमस्ते स्तुरणप्रिये उमेशाखम्भरी श्वेते कृष्णे कैठवनाशिनी हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते। कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान् त्वं जम्भनी मोहिनी च माया ह्रीः श्रीस्तथैव च सन्ध्या प्रभावती चैव सावित्री जननी तथा तुष्टिः पुष्टिर्धृतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजिरे। इति श्रीमन्महाभारते भीष्मपर्वाणि त्रयोविंशोऽध्यायो अर्जुनकृत श्रीदुर्गास्तोत्रं सम्पूर्णं। श्रीमात्रे नमः। अर्जुनकृत श्रीदुर्गास्तोत्रम्। अर्जुन उवाच। नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कुमारी कालिका पाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते। चण्डि चण्डे नमस्तुभ्यं तारिणी वरवर्णिनि कात्यायनी महाभागे कराली विजये जये शिखिपिञ्छध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गखेटकधारिणि गोपेन्द्रस्यानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषासुप्रिये नित्यं कौशिकी पीतवासिनी अट्टहासे कोकमुखे नमस्ते स्तुरणप्रिये उमेशाखम्भरी श्वेते कृष्णे कैठवनाशिनी हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते। कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान् त्वं जम्भनी मोहिनी च माया ह्रीः श्रीस्तथैव च सन्ध्या प्रभावती चैव सावित्री जननी तथा तुष्टिः पुष्टिर्धृतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजिरे। इति श्रीमन्महाभारते भीष्मपर्वाणि त्रयोविंशोऽध्यायो अर्जुनकृत श्रीदुर्गास्तोत्रं सम्पूर्णं। श्रीमात्रे नमः। अर्जुनकृत श्रीदुर्गास्तोत्रम्। अर्जुन उवाच। नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कुमारी कालिका पाली कपिले कृष्णपिङ्गळे भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते चण्डिचण्डे नमस्तुभ्यं तारिणी वरवर्णिनी कात्यायनी महाभागे कराली विजये जये शिखिपिञ्छध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गखेटकधारिणी गोपेन्द्रशानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषासुरप्रिये नित्यं कौशिकीपीतवासिनी अट्टहासे कोकमुखे नमस्तेऽस्तु रणप्रिये उमेशाखम्भरी श्वेते कृष्णे कैटभनाशिनी हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते। कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान्। त्वं जम्भनी मोहिनी च माया ह्रीः श्रीस्तथैव च सन्ध्या प्रभावती चैव सावित्री जननी तथा तुष्टिः पुष्टिर्धृतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वत्प्रसादात् रणाजिरे। इति श्रीमन्महाभारते भीष्मपर्वाणि त्रयोविंशोऽध्यायो अर्जुनकृतश्रीदुर्गास्तोत्रं सम्पूर्णं। श्रीमात्रे नमः। अर्जुनकृतश्रीदुर्गास्तोत्रम्। अर्जुन उवाच। नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कुमारी कालिका पाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते चण्डिचण्डे नमस्तुभ्यं तारिणी वरवर्णिनी कात्यायनी महाभागे कराली विजये जये शिखिपिञ्छध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गखेटकधारिणी गोपेन्द्रशानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषासुरप्रिये नित्यं कौशिकीपीतवासिनी अट्टहासे कोकमुखे नमस्तेऽस्तु रणप्रिये उमेशाखम्भरी श्वेते कृष्णे कैटभनाशिनी हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते। कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान्। त्वं जम्भनी मोहिनी च माया ह्रीः श्रीस्तथैव च सन्ध्या प्रभावती चैव सावित्री जननी तथा तुष्टिः पुष्टिर्धृतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वत्प्रसादात् रणाजिरे। इति श्रीमन्महाभारते भीष्मपर्वाणि त्रयोविंशोऽध्याये अर्जुनकृतश्रीदुर्गास्तोत्रं सम्पूर्णं। श्रीमात्रे नमः। अर्जुनकृतश्रीदुर्गास्तोत्रम्। अर्जुन उवाच। नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कुमारी कालिका पाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते चण्डिचण्डे नमस्तुभ्यं तारिणी वरवर्णिनी कात्यायनी महाभागे कराली विजये जये शिखिपिञ्छध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गखेटकधारिणी गोपेन्द्रशानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषासुरप्रिये नित्यं कौशिकीपीतवासिनी अट्टहासे कोकमुखे नमस्तेऽस्तु रणप्रिये उमेशाखम्भरी श्वेते कृष्णे कैटभनाशिनी हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते। कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान्। त्वं जम्भनी मोहिनी च माया ह्रीः श्रीस्तथैव च सन्ध्या प्रभावती चैव सावित्री जननी तथा। तुष्टिः पुष्टिर्धृतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः। स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजिरे। इति श्रीमन्महाभारते भीष्मपर्वाणि त्रयोविंशोऽध्यायो अर्जुनकृतश्रीदुर्गास्तोत्रं सम्पूर्णं। श्रीमात्रे नमः। अर्जुनकृतश्रीदुर्गास्तोत्रम्। अर्जुन उवाच। नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कुमारी कालिका पाली कपिले कृष्णपिङ्गळे भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते चण्डिचण्डे नमस्तुभ्यं तारिणी वरवर्णिनी कात्यायनी महाभागे कराळी विजये जये शिखिपिञ्छध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गखेटकधारिणी गोपेन्द्रशानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषासुप्रिये नित्यं कौशिकी पीतवासिनी अट्टहासे कोकमुखे नमस्ते स्तुरणप्रिये उमेशाखम्भरी श्वेते कृष्णे कैटभनाशिनी हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते। कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान् त्वं जम्भनी मोहिनी च माया ह्रीः श्रीस्तथैव च सन्ध्या प्रभावती चैव सावित्री जननी तथा तुष्टिः पुष्टिर्धृतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः। स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजिरे। इति श्रीमन्महाभारते भीष्मपर्वाणि त्रयोविंशोऽध्यायो अर्जुनकृतश्रीदुर्गास्तोत्रं सम्पूर्णं। श्रीमात्रे नमः। अर्जुनकृत श्रीदुर्गास्तोत्रम्। अर्जुन उवाच। नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कुमारी कालिका पाली कपिले कृष्णपिङ्गळे भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते चण्डिचण्डे नमस्तुभ्यं तारिणी वरवर्णिनी कात्यायनी महाभागे कराळी विजये जये शिखिपिञ्छध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गखेटकधारिणी गोपेन्द्रशानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषासुप्रिये नित्यं कौशिकी पीतवासिनी अट्टहासे कोकमुखे नमस्ते स्तुरणप्रिये उमेशाखम्भरी श्वेते कृष्णे कैटभनाशिनी हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते। कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान् त्वं जम्भनी मोहिनी च माया ह्रीः श्रीस्तथैव च सन्ध्या प्रभावती चैव सावित्री जननी तथा तुष्टिः पुष्टिर्धृतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः। स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजिरे। इति श्रीमन्महाभारते भीष्मपर्वाणि त्रयोविंशोऽध्यायो अर्जुनकृतश्रीदुर्गास्तोत्रं सम्पूर्णं। श्रीमात्रे नमः। अर्जुनकृतश्रीदुर्गास्तोत्रम्। अर्जुन उवाच। नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कुमारी कालिका पाली कपिले कृष्णपिङ्गळे भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते चण्डिचण्डे नमस्तुभ्यं तारिणी वरवर्णिनी कात्यायनी महाभागे कराळी विजये जये शिखिपिञ्छध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गखेटकधारिणी गोपेन्द्रशानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषासुप्रिये नित्यं कौशिकी पीतवासिनी अट्टहासे कोकमुखे नमस्ते स्तुरणप्रिये उमेशाखम्भरी श्वेते कृष्णे कैटभनाशिनी हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते। कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान्। त्वं जम्भनी मोहिनी च माया ह्रीः श्रीस्तथैव च। सन्ध्या प्रभावती चैव सावित्री जननी तथा। तुष्टिः पुष्टिर्धृतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी। भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः। स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना। जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजिरे। इति श्रीमन्महाभारते भीष्मपर्वाणि त्रयोविंशोऽध्यायो अर्जुनकृतश्रीदुर्गास्तोत्रं सम्पूर्णं। श्रीमात्रे नमः।